पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे पदाय च दूरे पदाय च नमो हन्त्रे च हनीयते च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः तीर्थ्याय च पोल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः शैप्याय च भेन्याय च नमः सिगत्याय च प्रभात्याय च नमः इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कवर्धिने च पुलस्तये च नमः गोष्ठ्याय च गृह्याय च नमः कल्प्याय च घेक्याय च नमः काट्याय च कक्वरेष्ठाय च नमो आहृदय्याय च निवेश्याय च नमः पाकं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमः लोप्याय च लप्याय च नमः ऊर्व्याय च सौर्म्याय च नमः पर्ण्याय च पर्णयध्याय च नमः पकुरमाणाय च विघ्नदे च नमः अखिलदे च प्रकिददे च नमः वकिरिकेभ्यः देवानागमृतयेभ्यो नमः विक्षीणकेभ्यः नमः वीणवद्केभ्यो नमः आनिर्हदेभ्यो नमः आमिवद्केभ्यः